वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात्। श्रीलक्ष्मी हयग्रीव सहस्रनामस्तोत्रम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरतवक्त्राद्याः पारिषद्याः परशतम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। श्रीकाश्यप उवाच तात मे श्रीहयग्रीव नाम्नां साहस्रमुत्तमम् अध्येतुं जायते काङ्क्षा तत्प्रसीद मयि प्रभो। इति पृष्टस्ततोवाच ब्रह्मा लोकपितामहः श्रेयसामपि च श्रेयः काश्यपेह विशाम्पते। अमत्या विहितं पापं मूलतो हि विनश्यति रहस्यानां रहस्यं च पावनानां च पावनम्। प्रायश्चित्ते कृते तस्य कर्ता न निरयी भवेत् कामदस्तु कृते पापे प्रायश्चित्तशतेन च तन्न नश्यति तत्कर्ता व्यवहार्यस्तु जायते। एवं दुरपनोदानां बुद्धिपूर्वमहांहसाम् आवर्जनकराणामप्यन्ते निष्कृतिरीरिता। प्रणम्य मानसदया मन्त्ररत्नानुकीर्तनम् हंसनाम सहस्रस्य पठनं शिरसान्वहम् प्रणम्य भगवद्भक्तपादोदकनिषेवनम् तदेतत्त्रितयं सर्वपापसङ्घातनाशनम् इतीतं परमं गुह्यं हंसो हयशिरो हरिः। वेदोपदेशसमये मां निबोध्योपतिष्ठवान् अनेन मन्त्ररत्नेन महाश्वशिरसो हरेः सहस्रनामभिस्तुल्या निष्कृतिर्नेतरां हसाम् अनन्य भगवद्भक्तपादोदकनिषेवनम्। एतद्वयोपदेशाङ्गम् आदौ स्वीकार्यमिष्यते इत्युक्त्वानन्दगरुडविश्वक्सेन पदोदकम् आदौ मां प्राशयन्नन्दे परिशुष्कीकृतां हसे। आत्मनो नाम साहस्रं शर्षिच्छन्दोदिदैवतम् सन्न्यासमुद्रिकोपेदं मह्यं साङ्गमुपादिशत्। यथावत्तदिदं वत्स दद्यां ते शृणु तत्त्वतः यत्प्राप्याद्यन्त्यकी वृत्ति निवृत्त्या मोक्षमेष्यति। हयास्य नाम साहस्रस्तोत्रराजस्य वैभवम् ऋषिः श्रीमान् हयग्रीवो विद्यामूर्तिः स्वयं हरिः देवता च स एवास्य छन्दोऽनुष्टुपिति श्रुतम्। हंसो हंसोऽहमित्येते बीजं शक्तिस्तु कीलकम् हंसीं हंसोऽहमित्येते प्राग्जप्यामनवस्त्रयः। एकैकस्य दशावृत्तिरिति सङ्ख्या विधीयते प्रणवत्रयमस्त्रं स्यात् कवचं श्रीश्रियो भवेत्। श्रीविभूषण इत्येतत् हृदयं परिकीर्तितम् परो रजाः परं ब्रह्मेत्यपि योनिरुदाहृता। ध्यानं विद्यामूर्तिरिति विश्वात्मेति च कथ्यते। विश्वमङ्गलनाम्नोऽस्य विनियोगो यथा रुचि भ्रूनेत्रश्रोत्रनासाहण्वोष्ठतालूदरे क्रमात् षोडशस्वरविन्यासो दक्षिणारम्भमिष्यते। जिह्वातलेऽपि तन्मूले स्वरावन्त्यौ च विन्यसेत् तथा तालुद्वयन्यासं शगामस्तु परित्यजेत्। अयं हि विद्या कामानामाद्यस्त्वन्यफलैषिणाम् दोपसत्यङ्गुलिशीर्षे वर्गान् कचटतान्यसेत्। पार्श्वयोस्तु बभौ पृष्ठो दरयोस्तु बभौ न्यसेत्। मकारं हृदयेऽन्यस्य जीवे वा पञ्चविंशके नाभिपायूदरे गुह्ये यरलवान्निक्षिपेत्। शशौ कुण्डलयोः शीर्षे हारे च कटिसूत्रके। सहौ हृदब्जे हार्दे च लमापादशिखं न्यसेत्। क्षं च शीर्षादिपादान्तम् मातृकान्यास एष तु। अस्य श्रीहयग्रीवसहस्रनामस्तोत्रमहामन्त्रस्य श्रीहयग्रीव ऋषिः, अनुष्टुप् छन्दः, श्रीहयग्रीवः परमात्मा देवता, हंस इति बीजम्, हंसोऽहमिति शक्तिः, हंसां हंसीमिति कीलकम्, ॐ ॐ ॐ इत्यस्त्रम्, श्रीश्रिय इति कवचम्, श्रीविभूषण इति हृदयम्, परोरजाः परम् ब्रह्मेति योनिः, विद्यामूर्तिर्विश्वात्मा इति ध्यानम्। हंसामङ्गुष्ठाभ्यां नमः, हंसीं तर्जनीभ्यां नमः, हंसूं मध्यमाभ्यां नमः, हंसों अनामिकाभ्यां नमः, हंसौं कनिष्ठिकाभ्यां नमः, हंसः करतलकरपृष्ठाभ्यां नमः, हंसां ज्ञानाय हृदयाय नमः, हंसीं ऐश्वर्याय शिरसे स्वाहा, हंसूं शक्त्यै शिखायै वौषट्, हंसों बलाय कवचाय हुं, हंसौं तेजसे नेत्राभ्यां वौषट्, हंसः वीर्याय अस्त्राय फट्। ॐ इति दिग्बन्धः। ॐ अं भृगोः, इं ईं नेत्रयोः, उं ऊं श्रोत्रयोः, ऋं ऋं नासिकयोः, लुं लूं कपोलयोः, ऐं ऐं ओष्ठयोः, ॐ औं दन्तपङ्क्तयोः, अं जिह्वातले, अह जिह्वामूले, कवर्गं दक्षिणे बाहुमूले कूर्बरे मणिबन्धे करतले हस्ताग्रे, चवर्गं वामे बाहुमूले कूर्बरे मणिबन्धे करतले हस्ताग्रे, प्रवर्गं दक्षिणे पादमूले जानुनी पादपार्ष्णौ पादतले पादाग्रे, तवर्गं वामे पादमूले जानुनी पादपार्ष्णौ पादतले पादाग्रे, पफौ पार्श्वयोः, बभौ पृष्ठोदरयोः, मं हृदि, यं रं लं वं नाभौ उदरे गुह्ये, शशौ हस्तयोः, सहौ शीर्षे कठ्यां, लक्षौ हृदब्जे हार्दे इति मातृकान्यासः। ध्यानम्। विद्यामूर्तिमखण्डचन्द्रवलयश्वेतारविन्दस्थितम् हृद्यापं स्फटिकाद्रिनिर्मलतनुं विद्योतमानं श्रिया वामाङ्गस्थितवल्लभां प्रति सदा व्याख्यान्तमाम्नाय वा कर्तानादिमपूरुषं हयमुखं ध्यायामि हंसात्मकम्। विश्वात्मा विशदप्रभा प्रतिलसद्वाग्देवतामण्डलो देवो दक्षिणपाणियुग्मविलसद्बोधाङ्गचक्रायुधः वामोदग्रकरे धरं दधिधरेणाश्लिष्योष्णारमाम् हस्ताग्रे धृतपुस्तकः सदयतां हंसो हिरण्यच्छदः। ॐ श्रीं हंसोऽहमैमों क्लीं श्रीश्रियश्रीविभूषणः। परो रजाः परं ब्रह्म भूर्भुवः सुवनादिमः। भास्वान् भगश्च भगवान् स्वस्ति स्वाहा नमः स्वधा। श्रौषट् वौषट् अलं हुं फट् हुं ह्रीं रों ह्लौं यथा तथा। कल्कग्रीवः कलानाथः कामदः करुणाकरः। कमलाद्युषितोत्सङ्गक्षये कालीवशानुगः। निषच्छोपनिषच्छादनीचैरुच्चैः समं सह। शश्वद्युगपदन्याय शनैरेको बहुर्ध्रुवः। भूतभृद्भूरितः साक्षी भूतादिः पुण्यकीर्तनः। भूमा भूमिरतोन्नद्धः पुरुभूतः पुरुष्टुतः। प्रफुल्लपुण्डरीकाक्षः परमेष्टी प्रभावनः। प्रभुर्भर्गः सदां बन्धुर्भयध्वंसी भवापनः। उद्यन् गुरुशयो हुङ्कृद्गुरुगाय गुरुक्रमः। उदारस्त्रियुगस्त्र्यात्मा निदानं निलयो हरिः। हिरण्यगर्भो हेमाङ्गो हिरण्यश्मश्रुरीशिता। हिरण्यकेशो हिमः हेमवासाहितैक्षणः। आदित्यमण्डलान्तस्थो मोदमानः समोहनः। सर्वात्मा जगदाधारः सन्निधिः सारवान् स्वभूः। गोपतिर्गोहितो गोमी केशवः किन्नरेश्वरः। मायी माया विकृतिकृन्महेशानो महामहः। ममामिमी मुमो मृ मृ म्लृ म्लृ मे मैं तथैव च। मोमौं बिन्दुर्विसर्गश्च ह्रस्वो दीर्घः प्लुतस्वरः। उदात्तश्चानुदात्तश्च स्वरितः प्रचयस्तथा। खं खं घं घं ञं च चं छं झं झं यं झं ठमेव च। ढं ढं नं तं थं ततं च धं नं भं भं भमेव च। भं मं यं रं लं च वं श शं शं सं हं लमेव च। क्षं यमों व्यञ्जनो जिह्वा मूलीयोर्धविसर्गवान्। उपग्मानीय इति च संयुक्ताक्षरमेव च। पदं क्रियाकारकश्च निपातो गतिरव्ययः। सन्निधिर्योग्यताकाङ्क्षा परस्परसमन्वयः। वाक्यं पद्यं सम्प्रदायो भावः शब्दार्थलालितः। व्यञ्जनालक्षणा शक्तिः भागो रीतिरलङ्कृतिः। शय्या प्रौढिर्ध्वनिस्तद्वत् काव्यं सर्गक्रियारुचिः। नानारूपप्रबन्धश्च यशः पुण्यं महद्धनम्। व्यवहारपरिज्ञानं शिवेतरपरिक्षयः। सद्यः परमनिर्वाणं प्रियपद्योपदेशतः। संसारः प्रतिभा शिक्षा ग्रहणं धारणं क्रमः। आशुदास्वादिमा चित्रं विस्तारश्चित्रसंविधिः। पुराणमितिहासश्च स्मृतिसूत्रं च संहिता। आचार आत्मनस्तुष्टिराचार्याज्ञानधिक्रमः। श्रीमान् श्रीगिश्रियः शान्तः श्रीनिधिः श्रीनिकेतनः। श्रेयान् हयाननः श्रीधः श्रीमयः श्रितवत्सलः। हंसः शुचिसदादित्य वसुश्चन्द्रोऽन्तरिक्षसत्। होता च वेदिषन्द्योनिरतिथिरुद्रोणसद्भविः। दृशन् मृत्युश्च वरसद्अमृतं सप्तसद्वृषः। व्योमसद्विविधस्फोट शब्दार्थव्यङ्ग्यवैभवः। अब्जारसस्वादुतमो गोजो गेयो मनोहरः। ऋतजाः सकलं भद्रम् अद्रिजास्थैर्यमुत्तमम्। ऋतं समज्ञाद्वनृतं बृहत्सूक्ष्मवशानुगः। सत्यं ज्ञानमनन्तं यत्तत्सद्ब्रह्ममयोच्युतः। अग्रे भवन्नगो नित्यः परमः पुरुषोत्तमः। योगनिद्रापरस्वामी नित्यानपरनिर्वृतः। रसो रस्यो रसयिता रसवान् रसिकप्रियः। आनन्दो नन्दयन् सर्वानानन्दी हयकन्दरः। कालः काल्यश्च कालात्मा कालाभ्युद्दितजागरः। कालसाचिव्यकृत्कान्ता गदितव्याधिकालकः। दृङ्यञ्जनोदनञ्चोद्यल्लयसर्गो लघुक्रियः। विद्यासहायो वागीशो मातृकामण्डलीकृतः। हिरण्यं हंसमिथुनम् ईशानः शक्तिमाञ्जयी। गृहमेधी गुणी श्रीभूलीलालीलैकलालसः। अङ्गे नो दूह्य वाग्देवीमाचार्यकमुपाश्रितः। वेदवेदान्तशास्त्रार्थतत्त्वव्याख्यानतत्परः। ह्लौं ह्लूं हं हं हयो हंसूं हंसां हंसीं हसौं हसौं हसूं हं हरिणो हारी हरिकेशो हरेणितः। सनातनो निबीजः सन्नव्यक्तो हृदयेशयः। अक्षरः क्षरजीवेशः क्षमीक्षयकरोच्युतः। कर्ता कारयिता कार्यं कारणं प्रकृतिः कृतिः। क्षयक्षयमनामार्तो विष्णुर्जिष्णुर्जगन्मयः। सङ्कुचन् विकचन् स्थाणुर्निर्विकारो निरामयः। शुद्धो बुद्धः प्रबुद्धश्च स्निग्धो मुग्धः समुद्धतः। सङ्कल्पको बहुभवन् सर्वात्मा सर्वनामभृत्। सहस्रशीर्षः सर्वज्ञः सहस्राक्षः सहस्रपात्। व्यक्तो विराट् स्वराट् सम्राट् विश्वग्रूपबहुर्विदुः। मायावी परमानन्दो मान्यो मायाधिको महान्। वडपत्रशयो बालो ललन्नाम्नाय सूचकः। मुखन्यस्तकरग्रस्तपादाग्रपटलप्रभुः। नैद्रीहासाश्वसम्भूतज्ञाज्ञसात्विकतामसः। महार्णवाम्बुपर्यङ्गः पद्मनाभः परात्परः। ब्रह्मभूर्ब्रह्मभयहृद्हरिरोमुपदेशकृत्। मधुकैटभनिर्मादो मत्तब्रह्ममदापहः। वेदो विलाभवाघादिर्दयासारो मृषार्थदः। नारायणास्त्रनिर्माता मधुकैटभमर्दनः। वेदकर्ता वेदभर्ता वेदहर्ता विदाम्बरः। पुङ्कानुपुङ्गहेषाढ्यः पूर्णषाड्गुण्यविग्रहः। लालामृतगणव्याजवान्तनिर्दोषवर्णगः। उल्लोलध्वानधीरोद्य दुश्चैर्हलहलध्वनिः। कर्णादारभ्य कल्कात्मा कविः क्षीरोर्णवोपमः। शङ्की चक्री गदी खड्गी शार्ङ्गी निर्भयमुद्गरः। चिन्मुद्रा चिह्नितो हस्तदलविन्यस्तपुस्तकः। विद्यानाम्नीं श्रियं शिष्यां वेदयन्निजवैभवम्। अष्टार्णकं योऽष्टभुजो व्यष्टिसृष्टिकरः पिता। अष्टैश्वर्यप्रदो हृष्यदष्टमूर्तिपितृस्तुतः। आनीतवेदपुरुषो विधिवेदोपदेशकृत्। वेदवेदाङ्कवेदान्तपुराणस्मृतिमूर्तिमान्। सर्वकर्मसमाराध्यः सर्ववेदमयो विभुः। सर्वार्थतत्त्वव्याख्याता चतुष्षष्टिकलाधिपः। शुभयुक्सुमुखः शुद्धः सुरूपः सुगतिः सुधीः। सुव्रती संवृतिः शूरः सुतपाः सुष्टुतिः सुहृत्। सुन्दरः सुभगः सौम्यः सुगदः सुहृदां प्रियः। सुचरित्रः सुखदरः शुद्धः सत्त्वप्रदायकः। रजस्तमोहरो वीरो विश्वरक्षाधुरन्धरः। नरनारायण कृत्या गुरुशिष्यत्वमास्थितः। परावरात्मा प्रबलः पावनः पापनाशनः। दयागणः क्षमासारो वात्सल्यैकविभूषणः। आदिकूर्मो जगद्भर्ता महापोत्री महीधरः। तत्पित्स्वामी हरिर्यक्षो हिरण्यरिपुरैच्छिकः। प्रह्लादपालकः सर्वभयहर्ता प्रियं वदः। श्रीमुखालोकनस्रंशत्क्रौञ्चुकगुह्यकाञ्चनः। छत्रीकमण्डलधरो वामनो वदताम्बरः। पिशुनात्मोशनो दृष्टिलोपनो बलिमर्दनः। गुरुक्रमो बलिशिरो न्यस्ताङ्घ्रिर्बलिमर्दनः। जामदग्न्यः परशुभृद्वृद्धक्षत्रकुलोत्तमः। रामोऽभिरामः शान्तात्मा हरकोदण्डखण्डनः। शरणागतसन्त्राता सर्वायोध्यकमुद्यतः। सङ्कर्षणो मदोदग्रो बलवान्मुसलायुधः। कृष्णाक्लेशहरः कृष्णो महाव्यसनशान्तितः। इङ्कालितोत्तरागर्भ प्राणदः पार्थसारथिः। गीताचार्यो धराभारहारी षड्पुरमर्दनः। कल्की विष्णुयशस्सूनो कलिकालुष्यनाशनः। साधु दुष्कृत्परित्राण विनाशविहितोदयः। वैकुण्ठे परमे तिष्ठन् सुकुमारयुवाकृतिः। विश्वोदयस्थितिध्वंस सङ्कल्पेन स्वयं प्रभुः। मदनानां च मदनः मणिकोटीरमानितः। मन्दारमालिकापीठो मणिकुण्डलमण्डितः। सुस्निग्धनीलकुटिलकुन्तलः कोमलाकृतिः। सुललाटः सुतिलकः सुभ्रूगः सुकपोलकः। सिद्धः सदा सदा लोकसुधास्यन्तिरधच्छदः। दारका घोरकारार विनिर्मितरधच्छदः। सुधावर्ति परिस्फूर्ति शोभमानरधच्छदः। विष्टब्धो विपुलग्रीवो निभृतोच्चैश्रवस्थितिः। समावृत्तावतादोरु मुक्ता प्रालम्बभूषणः। रत्नाङ्गदी वज्रनिष्की नीलरत्नाङ्गकङ्कणः। हरिन्मणिगणाबद्ध शृङ्गलाकङ्गणोर्मिकः। सितोपवीतसंशिष्यन् पद्माक्षमणिमालिकः। श्रीचूर्णवद्वादशोर्ध्व पुण्डरेखा परिष्कृतः। पठदन्तुग्रजनवन् पवित्रसरशोभितः। पीनवक्षा महास्कन्धो विपुलोरुकटीतटः। कौस्तुभीवनमाली च कान्त्या चन्द्रायुधोपमः। मन्दारमालिका मोदी मञ्जुवागमलच्छविः। दिव्यगन्धो दिव्यरसो दिव्यतेजा दिवस्पतिः। वाचालो वाक्पतिर्वक्ता व्याख्याता वादिनाम् प्रियः। भक्तहन्मधुरो वादी जिह्वा भद्रासनस्थितः। स्मृतिसन्निहितस्निग्धः सिद्धितः सिद्धसन्नुतः। मूलकन्दो मुकुन्दो ग्लौ स्वयम्भूः शम्भुरैन्दवः। इष्टो मनुर्यमो कालकाल्यः कम्बुकलानिधिः। कल्यः कामयिता भीमः कादर्यहरणः कृतिः। सम्प्रियः पक्कणस्तर्क चर्चा निर्धारणादयः। व्यतिरेको विवेकश्च प्रवेगः प्रक्रमक्रमः। प्रमाणम् प्रतिभूः प्राज्ञः प्रज्ञापथ्या च धारणः। विधिर्विधाता व्यवधिरुद्भवः प्रभवस्थितिः। विषयः संशयः पूर्वपक्षः कक्ष्योपपादकः। राधान्तो विहितो न्यायः फलनिष्पत्तिरुद्भवः। नानारूपाणि तन्त्राणि व्यवहार्यो व्यवस्थितिः। सर्वसाधारणो देवः सात्वसाधुहिते रतः। सन्तासनातनो धर्मो धर्मैरर्च्यो महात्मभिः। छन्दोमयस्त्रिधामात्मा स्वच्छन्दश्छान्दसेडितः। यज्ञो यज्ञात्मको यष्टा यज्ञाङ्गोपगणो हविः। समिदाज्यम् पुरोडाशः शालास्थाली श्रुवश्रुचा। प्राग्वंशो देवयजनः परिधिश्च परिस्तरः। वेदिर्विहरणम् त्रेता पशुः पाशश्च संस्कृतिः। विधिर्मन्त्रोऽर्थवादश्च द्रव्यमङ्गश्च दैवतम्। स्तोत्रम् शस्त्रम् सामगीतिरुद्गीतः सर्वसाधनम्। याज्या पुरोऽनुवाक्या च सामिधेनी समूहनम्। प्रयोक्त्रात्मा प्रयोगश्च प्रपञ्चः प्राशुपाश्रमः। श्रद्धा प्रध्वंसना तुष्टिः पुष्टिः पुण्यम् रतिर्भवः। सदः सदस्य सम्पातः प्रश्नः प्रतिवचस्थितिः। प्रायश्चित्तम् परिष्कारधृतिर्निर्वहणम् फलम्। नियोगो भावना भाव्यम् हिरण्यम् दक्षिणानुतिः। आशीरयुपपत्तिश्च तृप्तिः स्वम् शर्म केवलम्। पुण्यक्षयः पुनः पात भयम् शिक्षा सुकर्दनः। कार्पण्यम् यातना चिन्ता निर्वेदश्च विहस्तता। देहभृत्कर्म सम्पात किञ्चित् कर्मानुकूलतः। अहेतुकतया प्रेम साम्मुख्यम् चाभ्यनुग्रहः। शुचिः श्रीमत्कुलजनो नेता सत्त्वाभिमानवान्। अन्तराय हरः पित्रोरतुष्टाहारदायकः। शुद्धाहारानुरूपाङ्गपरिणामविधायकः। श्रावपादादिविपदाम् परिहर्ता परायणः। शिरः पाण्यादिसन्धाता क्षेमकृत्प्राणदः प्रभुः। अनिर्गृणश्चाविषमः शक्तिहृदयदायकः। स्वेच्छाप्रसङ्गसम्पत्तिव्याजहर्षविशेषवान्। संवित्सन्धायकः सर्वजन्मक्लेशस्मृतिप्रदः। विवेकशोकवैराग्य भवभीतिविदायकः। गर्भस्याभ्यनुकूलादीनासान्ताद्वयसायनः। शुभवैजननोपेत सतनेहो जनिप्रदः। उत्तमायुःप्रदो ब्रह्मनिष्ठानुग्रहकारकः। स्वदासजननिस्तीर्ण तद्वंशजपरम्परः। श्रीवैष्णवोत्पादकृत स्वस्तिकावणिमण्डलः। आथर्वणोक्तैकशत मृत्युदूरक्रियापरः। दयाद्यष्टगुणादाता तत्तत्संस्कृतिसाधकः। मेधाविदाता श्रद्धाकृत्सौस्त्यदो जामिताहरः। विघ्ननुद्विजयाधाता देशकालानुकूल्यकृत्। विनेता सत्पदानेता दोषहृत्सुपदः सखा। प्रीतो भीतो रुचिकरो विश्वो विश्वहिते रथः। प्रमादहृत्प्राप्तकारी प्रद्युम्नो बलवत्तरः। साङ्गवेदसमायोक्ता सर्वशास्त्रार्थविद्धितः। ब्रह्मचर्यान्तरायज्ञः प्रियकृद्धितकृत्परः। चित्तशुद्धिप्रदश्चिन्ना अक्षचापल्यक्षमावहः। इन्द्रियार्थरचिच्छेत्ता विद्यैकव्यसनावहः। आत्मानुकूल्यरुचिकृत् अखिलार्थिविनाशकः। तितिषुहृद्वारवेदी गुरुसद्भक्तितेजनः। गुरुसम्बन्धघटको गुरुविश्वासवर्धनः। गुरूपासनसन्धाता गुरुप्रेमप्रवर्धनः। आचार्याभिमदैर्योक्ता पञ्चसंस्कृतिपावनः। गुरुद्धवृद्धिनैचल्यसन्धाता वहितस्थितिः। आपन्नाखिलरक्षार्थमाचार्यकमुपाश्रितः। शास्त्रपाणिप्रधानेन भवमग्नान् समुद्धरन्। पाञ्चकालिकधर्मेषु नैश्चल्यं प्रतिपादयन्। स्वदासाराधनाद्यर्थशुद्धद्रव्यप्रदायकः। न्यासविद्याविनिर्वोढा न्यस्तात्मपररक्षकः। स्वकैङ्कर्यैकरुचितः स्वदास्य प्रेमवर्धनः। आचार्यार्ताखिल द्रव्यः सम्भृत्यर्पणरोचकः। आचार्यस्य स्वसच्छिष्य जीवनैकरुचिप्रदः। आगत्य योजयन् दास हितैतकृतिजागरः। ब्रह्मविद्या समास्वाद सुहितः कृतसंस्कृतिः। सत्कारे विशधीधाता तरुण्यां शवबुद्धितः। शपां प्रत्याययन् व्यालीं सर्वत्र समबुद्धितः। सम्भाविताशेषदोषहृद्गुणन्यासरोचकः। महाविश्वाससन्धाता स्थैर्यदाता मदापहः। वादव्याख्यासुसिद्धान्त रक्षाहेतुस्वमन्त्रतः। स्वमन्त्रजपसंसिद्धि जङ्गालकवितोदयः। अतुष्टगुणवत्काव्यबन्धव्यामुक्तचेतनः। व्यङ्ग्यप्रदानरसवद्गद्यपद्यादिनिर्मितिः। स्वभक्तस्तुतिसन्तुष्टो भूयो भक्तिप्रदायकः। सात्विकत्यागसम्पन्न सत्कर्मकृतिप्रियः। निरन्तरानुस्मरण निजदासैकदास्य कृते। निष्कामवत्सलो नैश्च पावनेषु विनिर्वशन्। सर्वभूतभवद्भावं सम्पश्यत्सु सदा स्थितः। करणत्रयसारूप्य कल्याणवति सादरः। कथा कथेति कैङ्कर्य कामिनां शेषितां भजन्। परव्यूहादिनिर्दोष सुभाश्रयपरिग्रहः। चन्द्रमण्डलमध्यस्थ श्वेताम्बोरुहविष्टरः। ज्योत्स्नायमानाङ्गरुचि निर्धूतान्तर्बहिस्तमाः। भाव्यो भावयिता भद्रं पारिजातवनालयः। क्षीराब्धिमध्यमद्वीप बालकप्रपितामहः। निरन्तर नमो वाक शुद्धया जिह्राश्रयः। मुक्तितश्वेतमृद्रूप श्वेतद्वीपविभावनः। गरुडाहारितश्वेतमृद्भूत यदुभूतरः। भद्राश्वविर्षनिलयो भयहारी शुभाश्रयः। भद्रश्रीवत्सहाराढ्यः पञ्चरात्रप्रवर्तकः। भक्तात्मभावपवनः हार्देऽङ्गुष्ठप्रमाणवान्। स्वदाससत्कृताकृत्ये तन्मित्रारिषि योजयन्। प्राणानुद्रामयन्वूरीकृतप्रारब्धलोपणः। लघ्वैव शिक्षया पापमशेषमपि निर्नुदन्। त्रिस्तूर्णक्षोभताभूत सूक्ष्मैः सूक्ष्मवपुसृजन्। निरङ्कुशकृपापूरो नित्यकल्याणकारकः। मूर्धन्यनाड्यास्वान्दासन् ब्रह्मरन्ध्रातुदञ्जयन्। उपासनपरान् सर्वान् प्रारब्धम् अनुभावयन्। सर्वप्रारब्धदेहान्तेऽभ्यन्तिमं दिशन्। प्रभेदुषां भेषुजां च यमदृष्टिमभावयन्। दिव्यदेहप्रदः सूर्यं द्वयायन्मोक्षमेयुषाम्। आदिवाहिकसत्कारान् अध्वन्यापाद्यमानयन्। सर्वान् क्रतुभुजः शश्वत्प्राभृतानि प्रपातयन्। धुरन्धमायागान्धारं धृतं योगेन लङ्घयन्। स्वायत्सुदर्श विविध वीत्यन्तेनाध्वनानयन्। सीमन्तसिन्धुविरजां योगेनोद्धारयन् वशी। अमानवस्य देवस्य कलं शिरसि धारयन्। अनादिवासनां धून्वन् वैकुण्ठाभ्यासलोकयन्। अहेयमङ्गलोदार धनुदानात् सरूपयन्। सूरिजुष्टं सुकैकान्तं परमं पदमापयन्। अरण्याख्यामृताम्बोधि दर्शयन् श्रमणाशनः। दिव्योद्यानसरो वापि सरिन्मणिनकान्नयन्। ऐरं मदामृतसरो गमयन् सोपबृंहणः। अश्वत्थं सोमसवनं प्रापयन् विष्टरश्रवाः। दिव्याप्सरः समानीत ब्रह्मालङ्कारदायकः।